सरस्वती नृत्यतु वाचि मे सदा सुप्रभातं स्वागतं सर्वेभ्यः छात्रेभ्यः। दशमी कक्षायाः शेमुषि पाठ्यपुस्तके सूक्तयः इति पाठं पठन्तः स्मः। सु अधिकम् उक्तयः सूक्तयः सवर्णदीर्घसन्धिः अस्ति। पिता यच्छति पुत्राय बाल्ये विद्याधनं महत् पितास्य किं तपस्तेपे इत्युक्तिः तत्कृतज्ञता। पिता यच्छति पुत्राय बाल्ये विद्याधनं महत् पिता अस्य किं तपः तेपे इति उक्तिः तत्कृतज्ञता. The father gives the greatest wealth of knowledge to his son in the childhood. What the great penance my father has done, iti uktihi. These words shows the gratitude of the son. अत्र सन्देहः एवं समासाः वर्तन्ते, भवन्तः जानन्ति एव। प्रतिकक्षायामपि अहं वदन्नेव अस्मि, ध्यानेन पश्यन्तु। अवक्रता यथा चित्ते तथा वाचि भवेद् यदि तदेवाहुः महात्मानः समत्वमिति तथ्यतः. अवक्रता, वक्रादिकं तल, very important. As straightforwardness is there in the mind, if you have the same straightforwardness in your words, the great people call it as equality. त्यक्त्वा धर्मप्रदां वाचं परुषां योऽभ्युदीरयेत् परित्यज्य फलं पक्वं भुङ्क्ते पक्वं विमूढधीः. यः धर्मप्रदां वाचं परित्यज्य परुषां वाचम् अभ्युदीरयेत् सः विमूढधीः. पक्वं फलं परित्यज्य अपक्वं फलं भुङ्क्ते. One who uses harsh words when there are good words to speak, his mind is polluted. He is a man with polluted mind who is eating unripe fruits when there are ripe fruits are available. When ripe fruits are available, he is eating unripe fruits. Is it clear? Vimodadihi, very very important. Every class I am repeating you. Please keep it in mind. Vimudha dhihi yasya saha vimudha dhihi. विद्वांस एव लोकेऽस्मिन् चक्षुष्मन्तः प्रकीर्तिताः अन्येषां वदने ये तु ते चक्षुनामनि मते. Only the scholars are having the real eyes in this world. What others are having, it is just for the namesake. It cannot catch the good in the world. यत् प्रोक्तं येन केनापि तस्य तत्त्वार्थनिर्णयः कर्तुं शक्यो भवेद् येन स विवेक इति रितः. Whatever is spoken by others, if you have the talent of finding out the truthfulness of what others are speaking, you are having the viveka. Viveka means common sense or the maturity you can call. वाक्पटुर्धैर्यवान् मन्त्री सभायामप्यकातरः स केनापि प्रकारेण परैर्न परिभूयते. One who is having good oratory skills and very courageous and the minister, one who doesn't get scared to address to the masses, he cannot be defeated by anybody else. य इच्छत्यात्मनः श्रेयः प्रभूतानि सुखानि च न कुर्यादहितं कर्म स परेभ्यः कदापि च. One who wants his own progress and plenty of happiness, he should never hurt others. आचारः प्रथमो धर्मः इत्येतत् विदुषां वचः तस्मात् रक्षेत् सदाचारं प्राणेभ्योऽपि विशेषतः. That's why more than your life you have to
protect what? The good practices in you and keep it in practice. Having the good qualities is not enough. Keep the good qualities which you have in practice. There are still two more suktis are there. Let us read. See, अयं पाठः मूलतः तमिळ् भाषायाः तिरुक्कुरळ् नामक ग्रन्थात् गृहीतः अस्ति. अयं ग्रन्थः तमिळभाषायाः वेदः इति कथ्यते. People consider it as a Veda in Tamil. अस्य प्रणेता तिरुवळ्वरः वर्तते. प्रथमशब्दाब्दस्य अस्य कालः स्वीकृतः अस्ति. He belongs to the first century. धर्मार्थकामप्रतिपादकोऽयं ग्रन्थः त्रिषु भागेषु विभक्तो अस्ति. This book is divided into three parts. Tiru shabdah Shriwachaka. Tiru means wealth. अतः तिरुक्कुरल शब्दस्य अभिप्रायो भवति. The meaning of तिरुक्कुरल means श्रिया युक्ता वाणी, the words of wealth. अस्मिन् ग्रन्थे मानवानां कृते जीवनोपयोगि सत्यं सरस बोध गम्यपद्यैः प्रतिपादितम् अस्ति. It is very beautifully explained. We have studied this much. आचार प्रथमो धर्मः इति अस्माभिः पठितः अस्ति. एतत् वयम् एकवारं सर्वाः सूक्तयः पठिष्यामः. पिता यच्छति पुत्राय बाल्ये विद्याधनं महत् पितास्य किं तपस्तेपे इत्युक्तिः तत्कृतज्ञता. अवक्रता यथा चित्ते तथा वाचि भवेद् यदि तदेवाहुः महात्मानः समत्वमिति तथ्यतः. त्यक्त्वा धर्मप्रदां वाचं परुषां योऽभ्युदीरयेत् परित्यज्य फलं पक्वं भूते पक्वं विमूढधीः. विद्वांस एव लोकेऽस्मिन् चक्षुष्मन्तः प्रकीर्तिताः अन्येषां वदने ये तु ते चक्षुनामनि मते. यत् प्रोक्तं येन केनापि तस्य तत्त्वार्थनिर्णयः कर्तुं शक्यो भवेद्येन स विवेक इति रीतः. वाक्पटुर्धैर्यवान् मन्त्री सभायामप्यकातरः स केनापि प्रकारेण परैर्न परिभूयते. य इच्छत्यात्मनः श्रेयः प्रभूतानि सुखानि च न कुर्यादहितं कर्म स परेभ्यः कदापि च. आचारः प्रथमो धर्मः इत्येतत् विदुषां वचः. तस्मात् रक्षेत् सदाचारं प्राणेभ्योऽपि विशेषतः. अद्याभ्यासं पठामः. एकपदेन उत्तरत. प्रथमाभ्यासः अस्ति एकपदेन उत्तरत. पिता पुत्राय बाल्ये किं यच्छति? पिता पुत्राय बाल्ये किं यच्छति? What father gives to his son in the childhood? किं यच्छति? उत्तरं विद्याधनं. विद्याधनं. द्वितीयः प्रश्नः. विमूढधीः कीदृशीं वाचं परित्यजति? विमूढधीः कीदृशीं वाचं परित्यजति? The foolish mind fellow. What kinds of words he gives up? He gives up, not what he uses. Okay, you should be very careful in this question. Uttaram likhantu. Dharma pradam. Dharma pradam. Is it? He leaves the good words. तृतीयः प्रश्नः. अस्मिन् लोके के एव चक्षुष्मन्तः प्रकीर्तिताः? In this world, who are called the men with eyes? उत्तरं विद्वांसः. उत्तरं विद्वांसः. प्राणेभ्योऽपि कः रक्षणीयः? What should be protected more than the life? कः? सदाचारः. सदाचारः. The good practices you got. आत्मनः श्रेयः इच्छन् नरः कीदृशं कर्म न कुर्यात्. The man, one who likes his own progress,
what kind of work he should not do. उत्तरं लिखन्तु अहितम्. उत्तरम् अहितम्. पञ्चमप्रश्नः वाचि किं भवेत्. वाचि किं भवेत्. What should be there in your words. उत्तरम् अवक्रता. उत्तरम् अवक्रता. Simplicity, straightforwardness should be there in your words. द्वितीयः अभ्यासः स्थूलपदानि आधृत्य प्रश्ननिर्माणं कुरुता. विमूढधीः पक्वं फलं परित्यज्य अपक्वं फलं भुङ्क्ते. विमूढधीः कः. कः पक्वं फलं परित्यज्य अपक्वं फलं भुङ्क्ते. प्रथमवाक्यं संसारे विद्वांसः ज्ञानचक्षुभिः नेत्रवन्तः कथ्यन्ते. विद्वांसः, वेरी ट्रिकी क्वेश्चन, यू शुड बी वेरी केयरफुल. अत्र पश्यन्तु क्रियापदं बहुवचने अस्ति, तस्मात् कर्तृपदं बहुवचने अस्ति. प्रश्ननिर्माणं संसारे के ज्ञानचक्षुभिः नेत्रवन्तः कथ्यन्ते. विद्वांसः, डोंट टेक इट एज एकवचन, इट इज द बहुवचन के. द्वितीयं वाक्यं जनकेन सुताय शैशवे विद्याधनं दीयते. सुताय चतुर्थी विभक्ति एकवचनं. प्रश्नं कथं. जनकेन कस्मै शैशवे विद्याधनं दीयते. शैशवं नाम बाल्यं. तत्त्वार्थस्य निर्णयः विवेकेन कर्तुं शक्यः. अतीव सुलभमस्ति. षष्ठी विभक्ति एकवचनं. कस्य निर्णयः विवेकेन कर्तुं शक्यः. चतुर्थं वाक्यं धैर्यवान् लोके परिभवं न प्राप्नोति. लोके सप्तमी. धैर्यवान् कुत्र परिभवं न प्राप्नोति. धैर्यवान् कुत्र परिभवं न प्राप्नोति. अन्तिमम् आत्मकल्याणम् इच्छन् नरः परेषाम् अनिष्टं न कुर्यात्. आत्मकल्याणम् इच्छन् नरः केषां, कस् परस्य परयोः परेषां, कस्य कयोः, केषां, केषाम् अनिष्टं न कुर्यात्. पुनः वदामि. विद्वांसः के, सुताय कस्मै, तत्त्वार्थस्य कस्य, लोके कुत्र, परेषां केषाम्. अग्रिमाभ्यासं पठामः. पाठात् छित्त्वा अधोलिखितानां श्लोकानाम् अन्वयम् उचितपदक्रमेण पूरयताम्. पिता डैश बाल्ये महद्धनं विद्याधनं ददाति. कस्मै ददाति. पुत्राय. पिता पुत्राय बाल्ये महत् विद्याधनं ददाति. अस्य पिता किं तपः तीपे इत्युक्तिः तत् कृतज्ञता. इत्युक्तिः तत् कृतज्ञता. येन डैश प्रोक्तं, येन केन यत् प्रोक्तं, तस्य तत्त्वार्थनिर्णयः येन कर्तुं शक्यः भवेत्. येन कर्तुं शक्यः भवेत् सः विवेकः इति ईरितः. इति ईरितः. ईरितः नाम कथितः. ईरितः इज ए वर्ब. यः आत्मनः श्रेयः प्रभूतानि सुखानि च इच्छति. प्रभूतानि सुखानि च इच्छति. परेभ्यः अहितम्. अहितम् इति कस्य विशेषणं. कर्म. अहितं कर्म कदापि च न कुर्यात्. कदापि च न कुर्यात्. So before you fill these anvayas, if you read the shlokas, that will help you very much. पिता यच्छति पुत्राय बाल्ये विद्याधनं महत् पितास्य किं तपस्तेपे इत्युक्तिस्तत् कृतज्ञता इति प्रथमश्लोकः.
यत् प्रोक्तं येन केनापि तस्य तत्त्वार्थनिर्णयः कर्तुं शक्यो भवेद्येन स विवेक इतीरितः इति द्वितीयश्लोकः। य इच्छत्यात्मनः श्रेयः प्रभूतानि सुखानि च न कुर्यादहितं कर्म स परेभ्यः कदापि च इति तृतीयः श्लोकः। भवतु शुभदिनं, भवतु अनुदिनं, गृहे एव तिष्ठन्तु, स्वस्थाः जीवन्तु। अग्रिमकक्षायाम् अनन्तर अभ्यासं पठिष्यामः। धन्यवादः।